वप्राणां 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 भेदनीं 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 यः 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 परिणतिं परिणतिं परिणतिम् अखिल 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 श्लाघनीयां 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 दधानः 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 क्षुण्णां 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 नक्षत्रमालां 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 दिशि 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 विकिरन् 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 विद्युता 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 तुल्यकक्ष्यः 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 निर्याणेन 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 उत्कटेन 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 प्रकटयति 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 नवं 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 दानवारिप्रकर्षम् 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 चक्राधीशस्य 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 भद्रः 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 वशयतु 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 भवतां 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 सह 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 प्रधिः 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 चित्तवृत्तिं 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 वप्राणां भेदनीं यः वप्राणां भेदनीं यः वप्राणां भेदनीं यः परिणतिमखिल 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 श्लाघनीयां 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 दधानः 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 क्षुण्णां नक्षत्रमालां क्षुण्णां नक्षत्रमालां क्षुण्णां नक्षत्रमालां दिशि दिशि विकिरन् दिशि दिशि विकिरन् दिशि दिशि विकिरन् विद्युतातुल्यकक्ष्यः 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 निर्याणेनोत्कटेन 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 प्रकटयति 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 नवं दानवारिप्रकर्षम् नवं दानवारिप्रकर्षम् नवं दानवारिप्रकर्षम् चक्राधीशस्य भद्रो चक्राधीशस्य भद्रो चक्राधीशस्य भद्रो वशयतु भवतां वशयतु भवतां वशयतु भवतां सप्रधिश्चित्तवृत्तिं सप्रतिष्ठितवृत्तिं सप्रतिष्ठितवृत्तिं वप्राणां भेदनीं यः परिणतिमखिलश्लाघनीयां दधानः वप्राणां भेदनीं यः परिणतिमखिलश्लाघनीयं दधानः वप्राणां भेदनीं यः परिणतिमखिलश्लाघनीयं दधानः क्षुण्णां नक्षत्रमालां दिशि दिशि विकिरन् विद्युतातुल्यकक्ष्यः क्षुण्णां नक्षत्रमालां दिशि दिशि विकिरन् विद्युतातुल्यकक्ष्यः क्षुण्णां नक्षत्रमालां दिशि दिशि विकिरन् विद्युतातुल्यकक्ष्यः निर्याणेनोत्कटेन
प्रकटयति नवं दानवारिप्रकर्षम् निर्याणेनोत्कटेन प्रकटयति नवं दानवारिप्रकर्षम् निर्याणेनोत्कटेन प्रकटयति नवं दानवारिप्रकर्षम् चक्राधीशस्य भद्रो वसयतु भवतां सप्रधिश्चित्तवृत्तिम् चक्राधीशस्य भद्रो वशयतु भवतां सप्रधिश्चित्तवृत्तिम् चक्राधीशस्य भद्रो वशयतु भवतां सप्रधिश्चित्तवृत्तिम् वप्राणां भेदनीं यः परिणतिमखिलश्लाघनीयां दधानः क्षुण्णां नक्षत्रमालां दिशि दिशि विकिरन् विद्युतातुल्यकक्ष्यः निर्याणेनोत्कटेन प्रकटयति नवं दानवारिप्रकर्षम् चक्राधीशस्य भद्रो वशयतु भवतां सप्रधिश्चित्तवृत्तिम्